हरि ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्ष्यायाः 41तमं दिनम्। अस्तु, अग्रिमं सूत्रम् अथवा अग्रिमं प्रकरणं वयं स्वीकुर्मः। तत्र सूत्रत्रयं वयम् एकवारं युगपत् पठामः। तत्र एकं सूत्रं परसवर्णप्रकरणात्, परसवर्णप्रकरणे त्रीणि सूत्राणि सन्ति। तत्र द्वे सूत्रे अनुस्वारविधायके अथवा अनुस्वारसम्बन्धसूत्रे द्वे, ततः परम् एकं पुनः लकार परसवर्ण लकार सूत्रमेकं तोर्लि इति तदेकं सूत्रं तत्र पठामः। अत्र अवशिष्टे द्वे सूत्रे अनुस्वारप्रकरणेन वयं पठामः। अनन्तरं उदः स्था स्तम्भोः इत्येतदेकं सूत्रं पूर्वसवर्णसूत्रम्। अन्ते झरो झरि सवर्णे एतद् लोपविधायकं सूत्रं। त्रीणि सूत्राणि वयम् अग्रे स्वीकुर्मः। एकं सूत्रं परसवर्णविधायकं सूत्रम्, अपरं सूत्रं पूर्वसवर्णविधायकं सूत्रं, ततः परं लोपविधायकं सूत्रं। त्रीणि सूत्राणि। सो इट्स् अ मिक्स् आफ् आल् त्री प्रकरणम्स्, बट् दिस् मेक्स् दट् फ्लो कम्प्लीट्। अस्तु, वयम् अग्रे आरम्भं कुर्मः। इदानीं तोर्लि इति एतत्तु परसवर्णविधायकं सूत्रम्। अत्र सरलं सूत्रम् एतत् एकवारं पठामः। अत्र तोः लि एवं पदद्वयम्। अत्र तोः इति षष्ठी एकवचनान्तं रूपं, लि इत्येतत्तु सप्तमी एकवचनान्तं रूपम्। अत्र अनुस्वारस्य इ परसवर्णः इत्यस्मात् परसवर्णः इति अनुवर्तते। तत्र पदार्थं पश्यामः चेत् तोः तन्नाम टैप् तवर्गीयस्य स्थाने इति अर्थः। तु इति चेत् तु वर्गः, तु वर्णो नाम वर्णाः, पञ्चतवर्गीयाः। अतः तोः नाम तवर्गीयस्य स्थाने किं भवति? लकारे परे, लि नाम लकारे परे। अत्र अर्थः कथं भवति? यत्र तु वर्णः तस्मात् परं लकारः यत्र भवति तत्र सर्वत्र तु वर्णस्य परसवर्णः तत्र आदेशः भवति इति अवगन्तव्यम्। अत्र परसवर्णः इति उदाहरणं परवर्णः नाम यत्र तु वर्णस्य परवर्णः कः? लकारः। अत्र तु वर्णः ततः परं लकारः भवति चेत् अस्य सूत्रस्य प्रसक्तिः अस्ति। तत् स्थाने तु वर्णस्य परसवर्णः भवति इति उच्यते। अत्र परवर्णः इति स्वीकुर्मः। परवर्णो नाम तु वर्णस्य परवर्णः लकारः। अतः लकारः परवर्णः। इदानीं परवर्णस्य सवर्णः एव परसवर्णः। तन्नाम लकारस्य सवर्णः सवर्णवर्णः कः अस्ति चेत् तत्र वर्णद्वयं भवति। अनुनासिकवर्णः एकः, निरनुनासिकः वर्णः एकः। अतः ल ल एवं वर्णद्वयं भवति। अतः इमौ द्वौ वर्णौ अपि लकारस्य सवर्णौ, तु वर्णस्य परसवर्णौ अवगम्यते इति मन्ये। इदानीं इमौ द्वौ एव वर्णौ तत्र तु वर्णस्थाने आदेशो भवतः इति अत्र सूत्रस्य अर्थः। पुनः कुत्र एतादृशप्रसक्तिः भवति इति पृच्छामश्चेत्, यत्र तवर्गः वर्णः प्लस् लकारः कुत्र भवति चेत्, यत्र यत्र पदान्ते तवर्गः भवति ततः परं लकारादिपदं ततः परम् आगन्तुं शक्यते। अतः तादृशस्थितिः दृश्यते। परन्तु कुत्रापि पदमध्ये तवर्गवर्णः ततः परं लकारः न दृश्यते। अतः वस्तुतः सर्वत्र अस्माभिः यद् दृश्यते तत्र सर्वत्रापि तवर्गीयः वर्णः पदस्य अन्ते भवति, ततः परं लकारादि किञ्चन रूपं ततः परं भवति। तथा एव अस्माभिः दृष्टम्। अतः तवर्गवर्णः सर्वदा पदान्ते एव भवति। यदि पदान्ते भवति इति कारणेन झलां जशोन्ते इत्यनेन तत्र सर्वदा जश्त्वं भवति। अतः यदि तकारः भवति तकारः वा थकारः वा धकारः वा भवतु, ते वर्णाः दकाराः भवन्ति। अतः यदा प्रक्रियासोपाने एतत् सूत्रं वयं प्रयोक्तुम् इच्छामः तदानीं वर्गतृतीयः वर्णः दकारः एव तत्र भवति।
अथवा अनुनासिकः तवर्ग्यः वर्णः नकारः भवति। अतः एतद् वर्णद्वयमेव तत्र भवितुम् अर्हति, ततः परं लकारः भवति। इदानीं तत्र परसवर्णः भवति इति कारणेन परसवर्णः तत्र परसवर्णौ द्वौ स्तः, लकारः अनुनासिकः लकारः, निरनुनासिकः लकारः। तत्र पुनः यथा पुनः परसवर्णयोः पुनः सवर्णवर्णः यः दृश्यते सः एव वर्णः तत्र पुनः अत्र स्थानभेदात् अत्र क्षम्यतां स्थानतुल्यत्वात् तत्र दकारस्य निरनुनासिकः लकारः, नकारस्य अनुनासिकः लकारः च आदेशो भवतः इति ज्ञातव्यम्। सवगम्यते इति मन्ये। अत्र यद्यपि तु वर्णात् परं लकारः इति उच्यते, इयं स्थितिः पदान्ते एव भवितुम् अर्हति। यदि पदान्ते तु वर्णः भवति चेत् तस्य जष्ट्वं भवति, तेन तत्र दकारः वा नकारः वा एव तत्र भवितुम् अर्हति। अत्र परसवर्णौ द्वौ भवतः, अनुनासिकः लकारः, निरनुनासिकः लकारः। अतः दकारस्य स्थाने निरनुनासिकः लकारः, नकारस्य स्थाने अनुनासिकः लकारः च आदेशौ भवतः। सम्यक् अवगम्यते इति मन्ये। इदानीं साक्षात् उदाहरणानि वयं पश्यामः। इदानीं तद् लय इत्यत्र पुनः तद् लय इत्यत्र तद् इति पदम्, अतः पदान्तजष्टुं भवति झलां जशोन्ते इत्यनेन, अतः तद् लयः। पुनः साक्षात् तत्र परसवर्ण तौर्लि इत्यनेन परसवर्णादेशः भवति, अतः दकारस्य निरनुनासिकः लकारः तत्र भवति, तेन तल् लयः इति रूपम्। अनन्तरं विद्वान् लिखति इत्यत्रापि एतदुदाहरणम् अनुनासिकस्य उदाहरणं। तत्र नकारः अस्ति, अनुनासिकः तवर्गीयः वर्णः, पुनः तत् स्थाने अनुनासिकः लकारः भवति, अतः विद्वान् लिखति इति रूपम्। पुनः अत्रापि वैकल्पिकं कार्यं नास्ति, तत्र एकमेव रूपं भवति, तल्लयः विद्वान् लिखति इति। यदा तदा तल्लयमयं भवति वा? किं स्थाने यत् अस्ति चेत् आम् यल्लयः इति भवति। यल्लयः भवति वा? आम् आम्। केवलं दकारस्य मात्र न, दकारस्य सर्वे व्यञ्जनानि लय आयाति चेत् अन्यानि व्यञ्जनानि न भवन्ति खलु, वर्गतृतीयः एव तत्र भवति, दकारः एव भवति अन्ते। आम् जष्टुम् अवश्यं भवति। आम् या अस्तु। हरि ओम्। ऋकारस्य रकारः ऋकारः अपि सवर्णः खलु, अत्र तद् नाम ऋकारः नास्ति खलु, अत्र लकारः नास्ति, लकारः अस्ति। लकारः अस्ति चेत् ऋकारः भवितुम् अर्हति। अस्तु। हरि ओम् महोदय। हरि ओम्। अत्र लकारः अनुनासिकलकारः इत्यतः लकारस्य उपरि एव चन्द्रबिम्बः भवति, परन्तु मया सर्वत्र पुस्तके अत्र द्वा आकारस्य उपरि एव चन्द्रबिम्बः अत्र लिखितं, तद् अशुद्धं खलु? अशुद्धम्। आम् आम्। प्रायशः अत्रापि किं भवति, मया यदि एतादृशं लिख्यते प्रायशः तदेव कारणं स्यात् इति मन्ये, परन्तु वस्तुतः लकारस्य एव अनुनासिकः भवति। यदि आकारस्य उपरि अनुनासिकः लिख्यते चेत् तर्हि अर्धलकारः सम्यक् लिख्यते। अत्र यदि लकारोत्तर यदि लकारोत्तरं तत्र यदि अनुनासिकचिह्नं लिख्यते, ततः परं लिख्यते इति भिन्नं दृश्यते इति कारणेन एतादृशं लिख्यते पुस्तकेषु, परन्तु तत्र वस्तुतः लकारस्य एव अनुनासिकत्वं। परन्तु अत्र एवं कुर्मः चेत् अत्र आकारः एव अनुनासिकः भवति।
आमाम् आकारस्य अनुनासिकत्वम् आम् दोषः एव। अस्तु, धन्यवादः। वयं पुनः मिलिष्यामः।